श्री पुरुषोत्तम क्षेत्र महात्म्यम। यथा सर्वेश्वरो विष्णु सर्वालोकतमोत्तमः तथा समस्ततीर्थानां वरिष्ठं पुरुषोत्तमम्। आदित्यानां यथा विष्णु श्रेष्ठत्वे समुदाहृतः तथा समस्ततीर्थानां वरिष्ठ पुरुषोत्तमम्। अकार सर्ववर्णानां गायत्री छन्दसा यथा तथा समस्ततीर्थानां वरिष्ठं पुरुषोत्तमम्। प्रह्लाद सर्वदैत्यानां राम शस्त्रभूतं यथा तथा समस्ततीर्थानां वरिष्ठं पुरुषोत्तमम्। देवर्षीणां यथा श्रेष्ठो नारदो मुनिषोत्तमः तथा समस्ततीर्थानां वरिष्ठं पुरुषोत्तमम्। ब्रह्म पुराण।